अच महाराजवर्मणः पुत्राय चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु। वासिष्ठमैत्रावरुणकौण्डिन्यत्रयार्धेय प्रवरान्विता वसिष्ठगोत्रोद्भवाय दशरथ महाराजवर्मणः पुत्राय चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु। वासिष्ठमैत्रावरुणकौण्डिन्यत्रयार्धेय प्रवरान्विता वसिष्ठगोत्रोद्भवाय साक्षात् लक्ष्मीनारायण स्वरूपो रामचंद्र स्वामिने कन्यार्थिने वराजः चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु। आङ्गीरथ आयास्य गौतमत्रयार्धेय प्रवरान्विता गौतमसगोत्रोद्भवा स्वर्णरो महाराजवर्मणोणत्रये चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु। आङ्गीरथ आयास्य गौतमत्रयार्धेय प्रवरान्विता गौतमसगोत्रोद्भवा ह्रस्वरो महाराजवर्मणः पौत्रे चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु। आङ्गीरथ आयास्य गौतमत्रयार्धेय प्रवरान्विता गौतमसगोत्रोद्भवा जनक महाराजवर्मणः पुत्रे चतुस्सागरपर्यन्तं गोब्राह्मणेभ्यः शुभं भवतु। आङ्गीरथ आयास्य गौतमत्रयार्धेय प्रवरान्विता गौतमसगोत्रोद्भवा साक्षात् महालक्ष्मी स्वरूपिणीः सीतादेवी नाम्नी वरार्थिनीं कन्याम्। Everybody repeat my words. वृणीध्वं वृणीमहे अहोदास्यामि। Offer the akshatas to Swami Padas. साम्राज्यं भोज्यं स्वराज्यं वैराज्यं पारमेहेष्ठ्यं राज्यं महाराज्यमाधिपत्यमयं यदस्कारं बलावन्तं प्रभुत्वं तमेव राजाधिपतिर्बभूव संकेतेन नागाश्वतिर्प्राणां सुमङ्गल्यं सततं दीर्घमायुः आगतायुवराज आसनार्थम् उदरग्रं पुष्पं दद्यात् अजन्ते विष्टरो विष्टरो विष्टरः प्रदद्विष्टुरिति पादप्रक्षालनं कुर्यात्। ॐ प्रदद्विष्णुस्तवते वीर्याय मृगोणभीमः कुतरो गिरिष्ठाः यस्योर्धुत्रविक्रमणेषु अधिक्षयन्ति भुवनानि विश्वाः। इमं मे गङ्गेत्यनुवाकेन पुष्पोदकस्तवनं कुर्यात्। ॐ इमं मे गङ्गे यमुने जगत्पति चतुर्थिस्तोमकं चतुर्धा वृष्णया अदग्निजामरद्भृतेर्दस्य याज्ञिकेये तृणुक्य सुशोमयः प्रतञ्च सत्यं चाभिधात्तपदोऽध्यजायत ततो रात्रिजायत ततः समुद्रो अर्णवः समुद्रादर्णवादुः संवत्सरो अजायतः समुद्रे सुवान इन्दुः पुष्पोदकस्तवनं कुर्यात्। समुद्रे सुवान इन्दुः अर्चत प्रार्चत इति देवम् अलङ्कृत्य अर्चत प्रार्चत प्रियमेधासो अर्चत अर्चन्तु पुत्रकाः उत पुरन्नदुष्मर्चतः अर्चत प्रार्चत सकलाराधनैः स्वर्चितमस्तु अथ मधुवर्कं दधिमधुरं मिश्रं स्वर्णपात्रे निधाय पवित्रध्वजं निक्षिप्य मधुवादेति मधु दधिक्रावन्नेति तदभिमन्त्र्य कट